स्वायम्भुवो मनुरथो जनसर्गशीलो दृष्ट्वा महीम् असमये सलिले निमग्ना स्रष्टारमापशरणदङ्कृसेवा ष्टाशयं मुनिचनैः सहसत्यलो कष्टं प्रजा सृजति मय्यवनी निमग्ना स्थानं सरोज भव इत्य एवमेश कथितो मनुना स्वयम्भू अम्भोरुहागाक्षव पातयुगं व्यचिन्ती हा विभो चलमगमन्यपि बम्बुरस्तात् अद्यापि मच्चति मही किमहं करोमि इत्थं त्वदङ्क्रियुगलं शरणं यदोऽस्य नासापुडा समभव शिशुकोलरूपि अङ्कुष्टमात्रवपुरुत्पतितः पुरस्तात् भू कुम्भि सदृश समजृम्भधास्त्वम् अप्रेये तथाविदमुदीक्ष्य भवन्तैः विस्मेरताय वा विधिरगाया सगसूनुभि स्वै कोसाय ിരുി മേ നജി തയാം വിചിന്തയതി ധാരി ശൈലമാത്രയ സദ്യോഭവൻ കിള ജഗർജിതോര ഘോ निनातमुपकर्ण्य जनस्तपस्ता सत्यस्थितांश्च मुनयो नुनुगुर्भवन्तं तल्स्तोत्र हर्षुलमना परिणद्य भूयस्तोयाशयम् विपुलमू ऊर्ध्वप्रसारि परिधूम्रविधूतरो मा प्रक्षिप्तबालति अवाङ्मुखघोरखोण तूर्ण प्रदीर्ण जलत शिशिरयन्नवतेरिधस्त्वम् अन्तर्जलं तदनुसङ्गुलनक्रचक्रम् भ्राम्यतिमिङ्गिलकुलं कलुषोर्मिमालविष्यभीषणरवेण रसातलस्तागम्बयन् वसुमतीम् अगवेशयस्त्वम् രസിത കൂടഗിരി ആപതുഗാന വിഗണയ സുരേ ദുരേണ വസുത അതഥ സലീനം अभ्युद्धरन्नथ दरा दशनाग्रलग्नमुस्ताङ्कुराङ्गित इवाधिकपीवरात्मा उद्धूदघोरसलिलाजलधेरुदञ्चन् क्रीडावराघवपुरीश्वर पाहिरो